ओम श्रौत्रार्हन्ति जनैर्गुण्यैर्महर्षिभिर्हरिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथिता स्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तुदादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र षष्ठः पाठः गतपाठः प्रवृत्तः। अस्मिन् षष्ठे पाठे वयं हिलभावकरणे शिलशिल उञ्छे मिलश्लेषणे लिख अक्षरविन्यासे कुटश्लेषणे लिख अक्षरविन्यासे कुट क्षन्तव्य मिल श्लेषणे लिख अक्षरविन्यासे कुटकौटिल्ये पुट संश्लेषणे कुचसंकोचने गुजशब्दे रक्षायां डिपक्षेपे छुरछेदने स्फुट विकसने मुट आक्षेपमर्दनयोः त्रुटछेदने तुटकलहकर्मणि चुटछुटछेदने जुडबन्धने कडमदे लुटसंश्लेषणे क्रीडघनत्वे कुडबाल्ये पुड उत्सर्गे घुटप्रतिघाते तुडतोडने थुडस्थुड संवरणे खुडछुड इत्येकेन एतद् थुड स्थुड इत्यत्र खुड छुड इत्यपि केचन पठन्ति इति। गतपाठे व्याख्यायां यः कोऽपि विचारः एव न प्रवृत्तः, अतः व्याख्याभागः गतपाठे न पठितः इति। अयं षष्ठः पाठः तुदादिप्रकरणस्य अस्माकं क्रमे प्रवृत्तः। अधुना तावत् तुदादिप्रकरणस्यास्य सप्तमः पाठः अस्माकं क्रमे आरब्धो भवति। तत्र अग्रिमः धातुः अस्माभिः पठनीयः वर्तते। स्फुर स्फुल सञ्चलने, एवं खलु? तत्र मूले उक्तं स्फुर स्फुरणे स्फुल सञ्चलने इत्येकेन। क्वचित् पाठः एवं दृश्यते, स्फुर स्फुरणे स्फुल सञ्चलने इति। क्वचित् स्फुर स्फुल इति धातुद्वयमपि सञ्चलनार्थे भवति इति। तत्र स्फुरति स्फुरतः स्फुरन्ति इत्यादीनि रूपाणि अस्माभिः अग्रे साधयिष्यन्ते, परन्तु धातोः प्रसङ्गद्वारा अथवा धातोः प्रसङ्गः प्रचलति अधुना, अतः एतद्धातुसम्बद्धां षत्वव्यवस्थां बोधयन्नस्ति ग्रन्थकारः। तत्र सूत्रम् अग्रे पठ्यते। स्फुरति स्फुलत्योर्निर्निविभ्यः, स्फुरति स्फुलत्योर्निर्निविभ्यः। तत्र स्फुरति स्फुलत्योः इति षष्ठीविभक्तेः द्विवचनं भवति। निर्निविभ्यः इति पञ्चमी विभक्तेः बहुवचनं च भवति। प्रथमस्य पदस्य विग्रहः इत्थं कर्तव्यः: स्फुरतिश्च स्फुलतिश्च स्फुरति स्फुलति तयोः स्फुरति स्फुलत्योः। द्वितीयस्य पदस्य विग्रहः एवं कर्तव्यः: निर्च निश्च विश्च निर्निवयः तेभ्यः निर्निविभ्यः। सम्यक्। इतरेतरयोगद्वन्द्वः एव पदद्वये अपि अत्र अस्ति।
व्याख्याता कथयति शिवादीनां वा इत्यतः वेत्यनुवर्तते। एवं खलु, शिवादीनां वाड्व्यवायेऽपि इति सूत्रं पूर्वं पठितमस्ति। तदा षत्वं वा स्यादिति मूले सूत्रार्थः द्रष्टव्यः। नाम शेषपूर्णेन सूत्रार्थः उक्तः वर्तते। स्फुरति स्फुलत्योः निर्निविभ्य, नाम एतेभ्यः उपसर्गेभ्यः परतः यदा एतद्धातुद्वयं भवति तदा अनयोः धात्वोः यः सकारः तस्य सकारस्य षकारः भवति इति विकल्पेन भवति। अतः निर इति उपसर्गपूर्वकतया निष्फुरति निः स्फुरति, नाम षत्वपक्षे निष्फुरति इति भवति, षत्वाभावपक्षे निः स्फुरति इति च भवति। एवं खलु। ततः तत्र एवमेव अन्येपि उपसर्गाः द्रष्टव्याः। निर्निविभ्यः, नाम अपरः नि इति अस्ति, तर्हि तत्र निष्फुरति निःस्फुरति, विस्फुरति विस्फुरति इति भविष्यति। समीचीनम्। आम्, इदानीम् अग्रे मूले कथयति स्फर इत्यकारोपधं केचित् पठन्ति। अस्तु, अकारोपधतया पश्चात् पश्यामः। आदौ तावत् एतद्धातोः सर्वाणि रूपाणि वदामः। स्फुरति स्फुरतः स्फुरन्ति, स्फुरसि स्फुरथः स्फुरथ, स्फुरामि स्फुरावः स्फुरामः। लिटि पुस्फोर पुस्फुरतुः पुस्फुरुः पुस्फुरिथः पुस्फुरथुः। पुस्फुरिथ इत्यत्र गाङ्गुडाद्भ्यां ण्यत् इति स्मर्तव्यम्। द्विवचने पुस्फुरथुः, बहुवचने पुस्फुर उत्तमपुरुषे। पुस्फोर पुस्फुरिव पुस्फुरिम। लुटि स्फुरिता स्फुरितारौ स्फुरितारः, स्फुरितासि स्फुरितास्थः स्फुरितास्थ, स्फुरितास्मि स्फुरितास्वः स्फुरितास्मः। लृटि स्फुरिष्यति स्फुरिष्यतः स्फुरिष्यन्ति, स्फुरिष्यसि स्फुरिष्यथः स्फुरिष्यथ, स्फुरिष्यामि स्फुरिष्यावः स्फुरिष्यामः। लोटि स्फुरतु स्फुरतात् स्फुरतां स्फुरन्तु, स्फुरस्फुरतात् स्फुरतं स्फुरत, स्फुराणि स्फुराव स्फुराम। लङि अस्फुरत् अस्फुरताम् अस्फुरन्, अस्फुरः अस्फुरतम् अस्फुरत, अस्फुरम् अस्फुराव अस्फुराम। विधिलिङि स्फुरेत् स्फुरेतां स्फुरेयुः, स्फुरेः स्फुरेतं स्फुरेत, स्फुरेयं स्फुरेव स्फुरेम। अशिलिङि स्फूर्यात् स्फूर्यास्तां स्फूर्यासुः, स्फूर्याः स्फूर्यास्तं स्फूर्यास्त, स्फूर्यासं स्फूर्यास्व स्फूर्यास्म। लुङि अस्फुरीत् अस्फुरिष्टाम् अस्फुरिषुः, अस्फुरीः अस्फुरिष्टम् अस्फुरिष्ट, अस्फुरिषम् अस्फुरिष्व अस्फुरिष्म। लृङि अस्फुरिष्यत् अस्फुरिष्यताम् अस्फुरिष्यन्, अस्फुरिष्यः अस्फुरिष्यतम् अस्फुरिष्यत, अस्फुरिष्यम् अस्फुरिष्याव अस्फुरिष्याम इति इमानि रूपाणि भवन्ति। ततः अग्रे धातुः भवति स्फुल। नाम अस्मिन्नेव अर्थे तस्य रूपाणि स्फुलति स्फुलतः स्फुलन्ति, स्फुलसि स्फुलथः स्फुलथ, स्फुलामि स्फुलावः स्फुलामः। लिटि पुस्फोल पुस्फुलतुः पुस्फुलुः पुस्फुलिथ, पुस्फुलथुः पुस्फुल, पुस्फोल पुस्फुलिव पुस्फुलिम। सम्यक्। ततः लुटि स्फुलिता स्फुलितारौ स्फुलितारः, स्फुलितासि स्फुलितास्थः स्फुलितास्थ, स्फुलितास्मि स्फुलितास्वः स्फुलितास्मः। लृटि
स्फुलिष्यति स्फुलिष्यतः स्फुलिष्यन्ति स्फुलिष्यसि स्फुलिष्यथः स्फुलिष्यथ स्फुलिष्यामि स्फुलिष्यावः स्फुलिष्यामः लोटी स्फुलतु स्फुलतात् स्फुलतां स्फुलन्तु स्फुलस्फुलतात् स्फुलतं स्फुलत स्फुलानि स्फुलाव स्फुलाम लङि अस्फुलत् अस्फुलताम् अस्फुलन् अस्फुलः अस्फुलतम् अस्फुलत अस्फुलम् अस्फुलाव अस्फुलाम विधिलिङि स्फुलेत् स्फुलेतां स्फुलेयुः स्फुलेः स्फुलेतं स्फुलेत स्फुलेयं स्फुलेव स्फुलेम आशीलिङि स्फुल्यात् स्फुल्यास्तां स्फुल्यासुः स्फुल्याः स्फुल्यास्तं स्फुल्यास्ता स्फुल्यासं स्फुल्यास्व स्फुल्यास्म लुङि अस्फुलीत् अस्फुलिष्टाम् अस्फुलिषुः अस्फुलीः अस्फुलिष्टम् अस्फुलिष्टा अस्फुलिषम् अस्फुलिष्व अस्फुलिष्म लृङि अस्फुलिष्यत् अस्फुलिष्यताम् अस्फुलिष्यन् अस्फुलिष्यः अस्फुलिष्यतम् अस्फुलिष्यत अस्फुलिष्यम् अस्फुलिष्याव अस्फुलिष्याम आम् मूले उक्तं खलु स्फर इत्यकारोपधं केचन पठन्ति तस्य लिटः एकं रूपं दत्तमस्ति पस्फार वयं तु अन्यानि रूपाणि अपि वदामः लटि स्फरति स्फरतः स्फरन्ति स्फरसि स्फरथः स्फरथ स्फरामि स्फरावः स्फरामः लिटि पस्फार पस्फरतुः पस्फरुः पस्फरिथ पस्फरथुः पस्फर पस्फार पस्फर पस्फरिव पस्फरिम अणुत्तमो वा लुटि स्फरिता स्फरितारौ स्फरितारः स्फरितासि स्फरितास्थः स्फरितास्थ स्फरितास्मि स्फरितास्वः स्फरितास्मः लृटि स्फरिष्यति स्फरिष्यतः स्फरिष्यन्ति स्फरिष्यसि स्फरिष्यथः स्फरिष्यथ स्फरिष्यामि स्फरिष्यावः स्फरिष्यामः लोटि स्फरतु स्फरतात् स्फरतां स्फरन्तु स्फर स्फरतात् स्फरतं स्फरत स्फराणि स्फराव स्फराम लङि अस्फरत् अस्फरताम् अस्फरन् अस्फरः अस्फरतम् अस्फरत अस्फरम् अस्फराव अस्फराम विधिलिङि स्फरेत् स्फरेतां स्फरेयुः स्फरेः स्फरेतं स्फरेत स्फरेयं स्फरेव स्फरेम आशीलिङि स्फर्यात् स्फर्यास्तां स्फर्यासुः स्फर्याः स्फर्यास्तं स्फर्यास्ता स्फर्यासं स्फर्यास्व स्फर्यास्म लुङि अस्फरीत् अस्फारि नैव अस्फारीत् अस्फारिष्टाम् अस्फारिषुः अस्फारीः अस्फारिष्टम् अस्फारिष्टा अस्फारिषम् अस्फारिष्व अस्फारिष्म लृङि अस्फरिष्यत् अस्फरिष्यताम् अस्फरिष्यन् अस्फरिष्यः अस्फरिष्यतम् अस्फरिष्यत अस्फरिष्यम् अस्फरिष्याव अस्फरिष्याम ततः अग्रे धातुः भवति स्फुड चुड ब्रुड एवं खलु संवर्णे इति एते संवर्णार्थकाः अन्ये च केचन धातवः वर्तन्ते स्फुटधातोः आदौ रूपाणि वदामः स्फुटति स्फुटतः स्फुटन्ति स्फुटसि स्फुटथः स्फुटथ स्फुटामि स्फुटावः स्फुटामः इति पुस्फोट पुस्फुटतुः पुस्फुटुः पुस्फुटिथ पुस्फुटथुः पुस्फुट पुस्फोट पुस्फुटिव पुस्फुटिम लुटि स्फुटिता स्फुटितारौ स्फुटितारः स्फुटितासि स्फुटितास्थः स्फुटितास्थ स्फुटितास्मि स्फुटितास्वः स्फुटितास्मः लृटि स्फुटिष्यति स्फुटिष्यतः स्फुटिष्यन्ति स्फुटिष्यसि स्फुटिष्यथः स्फुटिष्यथ स्फुटिष्यामि स्फुटिष्यावः स्फुटिष्यामः लोटि स्फुटतु स्फुटतात् स्फुटतां स्फुटन्तु स्फुटस्फुटतात् स्फुटतं स्फुटत स्फुटानि स्फुटाव स्फुटाम लङि
अस्फुटत् अस्फुटताम् अस्फुटन् अस्फुटः अस्फुटतम् अस्फुटत अस्फुटम् अस्फुटाव अस्फुटाम विधिः स्फुटेत् स्फुटेतां स्फुटेयुः स्फुटेः स्फुटेतं स्फुटेत स्फुटेयं स्फुटेव स्फुटेम आश्लिङ्गि स्फुट्यात् स्फुट्यास्तां स्फुट्यासुः स्फुट्याः स्फुट्यास्तं स्फुट्यास्त स्फुट्यासं स्फुट्यास्व स्फुट्यास्म लुङि अस्फुटीत् अस्फुटिष्टाम् अस्फुटिषुः अस्फुटीः अस्फुटिष्टम् अस्फुटिष्ट अस्फुटिषम् अस्फुटिष्व अस्फुटिष्म लृङि अस्फुटिष्यत् अस्फुटिष्यताम् अस्फुटिष्यन् अस्फुटिष्यः अस्फुटिष्यतम् अस्फुटिष्यत अस्फुटिष्यम् अस्फुटिष्याव अस्फुटिष्याम ततः अग्रे वर्तते चूड इति चूडति चूडतः चूडन्ति चूडसि चूडथः चूडथ चूडामि चूडावः चूडामः लिटि चुचोड चुचुडतुः चुचुटुः चुचुटिथ चुचुडथुः चुचुड चुचोड चुचुडिव चुचुडिम लुटि चुडिता चुडितारौ चुडितारः चुडितासि चुडितास्थः चुडितास्थ चुडितास्मि चुडितास्वः चुडितास्मः लृटि चुडिष्यति चुडिष्यतः चुडिष्यन्ति चुडिष्यसि चुडिष्यथः चुडिष्यथ चुडिष्यामि चुडिष्यावः चुडिष्यामः लोटि चुडतु चुडतात चुडतां चुडन्तु चुडतात चुडतं चुडत चुडानि चुडाव चुडाम लङि अचुडत् अचुडताम् अचुडन् अचुडः अचुडतम् अचुडत अचुडम् अचुडाव अचुडाम विधिलिङि चुडेत् चुडेतां चुडेयुः चुडेः चुडेतं चुडेत चुडेयं चुडेव चुडेम आशीर्लिङि चुड्यात् चुड्यास्तां चुड्यासुः चुड्याः चुड्यास्तं चुड्यास्त चुड्यासं चुड्यास्व चुड्यास्म लुङि अचुडीत् अचुडिष्टाम् अचुडिषुः अचुडीः अचुडिष्टम् अचुडिष्ट अचुडिषम् अचुडिष्व अचुडिष्म लृङि अचुडिष्यत् अचुडिष्यताम् अचुडिष्यन् अचुडिष्यः अचुडिष्यतम् अचुडिष्यत अचुडिष्यम् अचुडिष्याव अचुडिष्याम ततः अग्रे भवति धातु ब्रूड इति ब्रूडति ब्रूडतः ब्रूडन्ति ब्रूडसि ब्रूडथः ब्रूडथ ब्रूडामि ब्रूडावः ब्रूडामः लिटि बुब्रोड बुब्रूडतुः बुब्रुडुः बुब्रुडिथ बुब्रुडथुः बुब्रुड बुब्रोड बुब्रुडिव बुब्रुडिम लुटि ब्रूडिता ब्रूडितारौ ब्रूडितारः ब्रूडितासि ब्रूडितास्थः ब्रूडितास्थ ब्रूडितास्मि ब्रूडितास्वः ब्रूडितास्मः लृटि ब्रूडिष्यति ब्रूडिष्यतः ब्रूडिष्यन्ति ब्रूडिष्यसि ब्रूडिष्यथः ब्रूडिष्यथ ब्रूडिष्यामि ब्रूडिष्यावः ब्रूडिष्यामः लोटि ब्रूडतु ब्रूडतात् ब्रूडतां ब्रूडन्तु ब्रूडतात् ब्रूडतं ब्रूडत ब्रूडानि ब्रूडाव ब्रूडाम लङि अब्रूडत् अब्रूडताम् अब्रूडन् अब्रूडः अब्रूडतम् अब्रूडत अब्रूडम् अब्रूडाव अब्रूडाम विधिलिङि ब्रूडेत् ब्रूडेतां ब्रूडेयुः ब्रूडेः ब्रूडेतं ब्रूडेत ब्रूडेयं ब्रूडेव ब्रूडेम आशीर्लिङि ब्रूड्यात् ब्रूड्यास्तां ब्रूड्यासुः ब्रूड्याः ब्रूड्यास्तं ब्रूड्यास्त ब्रूड्यासं ब्रूड्यास्व ब्रूड्यास्म लुङि अब्रूडीत् अब्रूडिष्टाम् अब्रूडिषुः अब्रूडीः अब्रूडिष्टम् अब्रूडिष्ट अब्रूडिषम् अब्रूडिष्व अब्रूडिष्म लृङि अब्रूडिष्यत् अब्रूडिष्यताम् अब्रूडिष्यन् अब्रूडिष्यः अब्रूडिष्यतम् अब्रूडिष्यत अब्रूडिष्यम् अब्रूडिष्याव अब्रूडिष्याम सम्यक् अग्रे वर्तते क्रूडभृड निमज्जने इत्येके नाम क्रूड अपि च भृड इति एतद् धातुद्वयं निमज्जनार्थे भवति इति केचन कथयन्ति अस्तु क्रूड इत्यस्य रूपाणि वदामः क्रूडति क्रूडतः क्रूडन्ति क्रूडसि क्रूडथः क्रूडथः क्रूडामि क्रूडावः क्रूडामः ततः लिटि चुक्रोड चुक्रुडतुः चुक्रुडुः चुक्रोडिथ चुक्रुडथुः चुक्रुडिथ चुक्रुडथुः चुक्रुड उत्तमपुरुषे चुक्रोड चुक्रुडिव चुक्रुडिम लुटि क्रूडिता क्रूडितारौ क्रूडितारः क्रूडितासि क्रूडितास्थः क्रूडितास्थ क्रूडितास्मि क्रूडितास्वः क्रूडितास्मः लृटि क्रूडिष्यति क्रूडिष्यतः क्रूडिष्यन्ति क्रूडिष्यसि क्रूडिष्यथः क्रूडिष्यथ क्रूडिष्यामि क्रूडिष्यावः क्रूडिष्यामः
लोटि क्रूडतु क्रूडतात् क्रूडतां क्रूडन्तु क्रूडतात् क्रूडतं क्रूडत क्रूडानि क्रूडाव क्रूडाम लङि अक्रूडत् अक्रूडताम् अक्रूडन् अक्रूडः अक्रूडतम् अक्रूडत अक्रूडम् अक्रूडाव अक्रूडाम विधिनि क्रूडेत् क्रूडेतां क्रूडेयुः क्रूडेः क्रूडेतं क्रूडेत क्रूडेयं क्रूडेव क्रूडेम आशीर्लिङ्गि क्रूड्यात् क्रूड्यास्तां क्रूड्यासुः क्रूड्याः क्रूड्यास्तं क्रूड्यास्त क्रूड्यासं क्रूड्यास्व क्रूड्यास्मः लुङि अक्रूडीत् अक्रूडिष्टाम् अक्रूडिषुः अक्रूडीः अक्रूडिष्टम् अक्रूडिष्ट अक्रूडिषम् अक्रूडिष्व अक्रूडिष्मः विधि लृङि अक्रूडिष्यत् अक्रूडिष्यताम् अक्रूडिष्यन् अक्रूडिष्यः अक्रूडिष्यतम् अक्रूडिष्यत अक्रूडिष्यम् अक्रूडिष्याव अक्रूडिष्याम ततः अग्रे भृड् इत्यपि अस्ति खलु निमज्जने अस्यापि रूपाणि वदामः भृडति भृडतः भृडन्ति भृडसि भृडतः भृडथः भृडथ भृडामि भृडावः भृडामः विधिलिङ्गि बभ्रड बभ्रडत्तुः बभ्रुडुः बभ्रुडिथ बभ्रडथुः बभ्रड बभ्रड बभ्रुडिव बभ्रुडिम ततः लोटि भृडिता भृडिता भृडितारो भृडितारः भृडितासि भृडितास्थः भृडितास्थ भृडितास्मे भृडितास्वः भृडितास्मः लृटि भृडिष्यति भृडिष्यतः भृडिष्यन्ति भृडिष्यसि भृडिष्यथः भृडिष्यथ भृडिष्यामि भृडिष्यावः भृडिष्यामः लोटि भृडतु भृडतात् भृडतां भृडन्तु भृडभृडतात् भृडतं भृडत भृडानि भृडाव भृडाम लङि अभ्रडत् अभ्रडताम् अभ्रडन् अभ्रडः अभ्रडतम् अभ्रडत अभ्रडम् अभ्रडाव अभ्रडाम इति लिङि भृडेत् भृडेतां भृडेयुः भृडेः भृडेतं भृडेत भृडेयं भृडेव भृडेम आशीर्लिङ्गि भृड्यात् भृड्यास्तां भृड्यासुः भृड्याः भृड्यास्तं भृड्यास्त भृड्यासं भृड्यास्व भृड्यास्म लुङि अभ्रडीत् अभ्रडिष्टाम् अभ्रडिषुः अभ्रडीः अभ्रडिष्टम् अभ्रडिष्ट अभ्रडिषम् अभ्रडिष्व अभ्रडिष्म लृङि अभ्रडिष्यत् अभ्रडिष्यताम् अभ्रडिष्यन् अभ्रडिष्यः अभ्रडिष्यता तम् अभ्रडिष्यत अभ्रडिष्यम् अभ्रडिष्याव अभ्रडिष्याम इति इमानि रूपाणि भवन्ति अग्रे धातुः वर्तते गुरी उद्यमने अनुदात्तेत् गुरुते जुगुरे गुरते जुगुरे जुगुरे गुरिता नाम अनुदात्तेत् वर्तते तथा अनुदात्तेत्वात् आत्मनेपदे रूपाणि भवन्ति लटि गुरुते गुरेते गुरन्ते ईदित् खलु धातुः गुरु इति अवशिष्यते गुरसे गुरेथे गुरध्वे गुरे गुरावहे गुरामहे खलु लिटि जुगुरे जुगुराते जुगुरिरे जुगुरिषे जुगुराथे जुगुरिठे जुगुरिध्वे जुगुरे जुगुरिवहे जुगुरिमहे लुटि गुरिता गुरितारो गुरितारः गुरितासि गुरितास्थः गुरितास्थ गुरितास्मे गुरितास्वः गुरितास्मः लृटि गुरिष्यते गुरिष्येते गुरिष्यन्ते गुरिष्यसे गुरिष्येथे गुरिष्यध्वे गुरिष्ये गुरिष्यावहे गुरिष्यामहे लोटि गुरतां गुरेतां गुरन्तां गुरस्व गुरेथां गुरुध्वं गुरैगुरावहै गुरामहै लङि अगुरत् अगुरताम् अगुरन् अगुरः अगुरतम् अगुरत अगुरम् अगुराव अगुराम विधिलिङि गुरेत नैव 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 अगुरत अगुरेताम् अगुरन्त अगुरथाः अगुरेथाम् अगुरध्वम् अगुरे अगुरावहि अगुराम इति लङि विधिलिङि गुरेत गुरेयातां गुरेरन् गुरेथाः गुरेयातां गुरेध्वं गुरेय गुरेवहि गुरेमहि आशीर्लिङि गुरिशीष्ठ गुरिशीयास्तां गुरिशीरन् गुरिशीष्ठाः गुरिशीयास्तां गुरिशीध्वं गुरिशीय गुरिशीवहि गुरिशीमहि लुङि अगुरिष्ट अगुरिषाताम् अगुरिषत अगुरिष्ठाः अगुरिषाथाम् अगुरिध्वम् अगुरिषि अगुरिष्वहि अगुरिष्महि लृङि
अगुरिष्यत अगुरिष्येताम् अगुरिष्यन्त अगुरिष्यथाः अगुरिष्येथाम् अगुरिष्यध्वन् अगुरिष्ये अगुरिष्यावहि अगुरिष्यामहि। ततः अग्रे भवति धातुः ऊणु स्तवने। तत्र व्याख्याता कथयति ऊणोपदेशः। मूले उच्यते दीर्घान्तः, नाम ऊदित् नास्ति अयं धातुः, अयं दीर्घान्तः वर्तते। परिणूत गुणोदयः। परिणूत कथयति शुकः किति नेट् नाम इडागमः न भवति इति भावः। एवं खलु। अस्तु, स्तवनार्थे अयं धातुः, अतः नुवति इति रूपं भवति। अचिष्णुधातुः योर्यम् इत्यनेन सूत्रेण ऊणादेशः भवति। अतः लटि नुवति नुवतः नुवन्ति, नुवसि नुवथः नुवथ, नुवामि नुवावः नुवामः। लिटि नुनाव नुनुवतुः नुनुः, नुनुविथ नुनुवथुः नुनुव, नुनाव नुनव नुनुविव नुनुविम। लुटि नुमिता नुमितारो नुमितारः, नुमितासि नुमितास्थः नुमितास्था, नुमितास्मि नुमितास्वः नुमितास्मः। लृटि नुमिष्यति नुमिष्यथः नुमिष्यतः नुमिष्यन्ति, नुमिष्यसि नुमिष्यथः नुमिष्यथ, नुमिष्यामि नुमिष्यावः नुमिष्यामः। लोटि नुवतु नुवतात् नुवतां नुवन्तु, नुव नुवतात् नुवतं नुवत, नुवानि नुवाव नुवाम। लङि अनुवत् अनुवताम् अनुवन्, अनुवः अनुवतम् अनुवत, अनुवम् अनुवाव अनुवाम। विधिलिङि नुवेत् नुवेतां नुवेयुः, नुवेः नुवेतं नुवेत, नुवेयं नुवेव नुवेम। आशीलिङि नूयात् नूयास्तां नूयासुः, नूयाः नूयास्तं नूयास्त, नूयासं नूयास्व नूयास्म। लुङि अनुवीत् अनुविष्टाम् अनुविषुः, अनुवीः अनुविष्टम् अनुविष्ट, अनुविषम् अनुविश्व अनुविष्म। लृङि अनुविष्यत् अनुविष्यताम् अनुविष्यन्, अनुविष्यः अनुविष्यतम् अनुविष्यत, अनुविष्यम् अनुविष्याव अनुविष्याम। समीचीनं। ततः मूले तु नुवति अनुवीत् अनुवीत् इति रूपद्वयमेव दत्तमस्ति। धूविधूनने इत्यस्ति। धुवति। सम्यक् अन्यानि रूपाणि वदामः। धुवति धुवतः धुवन्ति, धुवसि धुवथः धुवथ, धुवामि धुवावः धुवामः। विधूननं नाम कम्पनं। लिटि दुधाव। मूले किमुक्तं? मूले उक्तम् इतश्चत्वारः परस्मैपदिनः। अस्तु, स्तवने इत्यतः आरभ्यते बहवः। अस्तु, धूविधूनने इत्यस्य लिटिरूपाणि कथयामः। दुधाव दुधुवतुः दुधुः, दुधुविथ दुधुवथुः दुधुव, दुधाव दुधुव दुधुविव दुधुम, दुधाव दुधव दुधुविव दुधुविम। लिटि लुटि धुविता धुवितारौ धुवितारः, धुवितासि धुवितास्थः धुवितास्थ, धुवितास्मि धुवितास्वः धुवितास्मः। लृटि धुविष्यति धुविष्यतः धुविष्यन्ति, धुविष्यसि धुविष्यथः धुविष्यथ, धुविष्यामि धुविष्यावः धुविष्यामः। लोटि धुवतु धुवतात् धुवतां धुवन्तु, धुव धुवतात् धुवतं धुवत, धुवानि धुवाव धुवाम। लङि अधुवत् अधुवताम् अधुवन्, अधुवः अधुवतम् अधुवत, अधुवम् अधुवाव अधुवाम। विधिलिङि धुवेत् धुवेतां धुवेयुः, धुवेः धुवेतं धुवेत, धुवेयं धुवेव धुवेम। आशीलिङि धूयात् धूयास्तां धूयासुः, धूयाः धूयास्तं धूयास्त, धूयासं धूयास्व धूयास्म। लुङि अधुवीत् अधुविष्टाम् अधुविषुः, अधुवीः अधुविष्टम् अधुविष्टा, अधुविषम् अधुविश्व अधुविष्म। लृङि अधुविष्यत् अधुविष्यताम् अधुविष्यन्, अधुविष्यः अधुविष्यतम् अधुविष्यत,
अधुष्यम् अधुष्याव अधुष्याम। समीचीनं। ततः अग्रे धातुः भवति गु पुरीषोत्सर्गे। पुरीषोत्सर्गार्थे अयं धातुः भवति। अकर्मकः एषः अस्माकं प्रान्तीयभाषासु अपि उच्यते। नाम पुरीषस्य नामान्तरमेव अस्ति गु इति। क्षन्तव्यम्। अतः तस्यापि शब्दस्य मूले अयं धातुः स्यात्। अस्तु, अन्यानि रूपाणि अधुना वदामः। नाम रूपाणि वदामः। गुवति गुवतः गुवन्ति, गुवसि गुवथः गुवथः, गुवामि गुवावः गुवामः। लिटि जुगाव जुगुवतुः जुगुवुः, जुगुविथ जुगुवथुः जुगुव। एवं खलु। मध्यमपुरुषे रूपद्वयं जुगुविथ जुगुथ, जुगुवथुः जुगुव। उत्तमपुरुषस्य एकवचने अपि रूपद्वयं जुगाव जुगव जुगुविव जुगुविम। लटि गुता गुतारौ गुतारः, गुतासि गुतास्थः गुतास्थ, गुतास्मि गुतास्वः गुतास्मः। लटि गुष्यति गुष्यतः गुष्यन्ते, गुष्यसि गुष्यथः गुष्यथः, गुष्यामि गुष्यावः गुष्यामः। व्यवहारः अस्य धातोः न्यूनः, परन्तु कर्तुं शक्यः प्रसङ्गानुरोधेन। अस्तु। लोटि गुवतु गुवतात् गुवतां, गुवन्तु गुव गुवतात् गुवतं, गुवत गुवानि गुवाव गुवाम। लङि अगुवत् अगुवताम् अगुवन्, अगुवः अगुवतम् अगुवत, अगुवम् अगुवाव अगुवाम। विधिङि गुवेत् गुवेतां गुवेयुः, गुवेः गुवेतं गुवेत, गुवेयं गुवेव गुवेम। आशीर्लिङि गूयात् गूयास्तां गूयासुः, गूयाः गूयास्तं गूयास्त, गूयासं गूयास्व गूयास्म। लुङि अगुषीत् अगुता लुङि एवं तत्र अगुषीत् अगुताम् अगुषुः, अगुषीः अगुतम् अगुतः, अगुषम् अगुष्व अगुष्म। लृङि अगुष्यत् अगुष्यताम् अगुष्यन्, अगुष्यः अगुष्यतम् अगुष्यत, अगुष्यम् अगुष्याव अगुष्याम। सम्यक्। ततः अग्रे धातुः भवति ध्रु। नैव मूले कानिचन रूपाणि धातोः दत्तानि, आं तानि सर्वाणि उक्तानि। जुगुविथ जुगुथ गुता गुष्यति अगुषित, आं ह्रस्वादङ्गात् अगुताम् अगुषुः। नाम लुङि पठितं विशेषं स्मारितवान् तावदेव। अस्तु, अग्रिमं धातुं पठामः। अग्रे धातुः वर्तते ध्रुगतिस्थैर्ययोः। गत्यर्थकोऽपि वर्तते, स्थैर्यार्थे अपि वर्तते। ध्रुव इति पाठान्तरम् आद्यस्य ध्रुवति इति गुवतिवत्, द्वितीयस्तु सेट् दुध्रुवित दुध्रुविता ध्रुविता ध्रुविष्यति ध्रुव्यात् अध्रुवित् अध्रुविष्टम् अध्रुविष्टाम्। अस्तु, भवतु। नाम आदौ तावत् वयं ध्रु इति धातोः रूपाणि कथयामः, तथा ध्रुव इत्यस्य अपि कथयामः। अस्तु। ततः ध्रुवति ध्रुवतः ध्रुवन्ति, ध्रुवसि ध्रुवथः ध्रुवतः, ध्रुवामि ध्रुवावः ध्रुवामः। लिटि दुध्राव दुध्रुवतुः दुध्रुवः, दुध्रुविथ दुध्रुवथुः दुध्रुव, दुध्राव दुध्रव दुध्रुविव दुध्रुविम। लुटि धृता धृतारो धृतारः, धृतासि धृतास्थः धृतास्थ, धृतास्मि धृतास्वः धृतास्मः। लृटि धृष्यति धृष्यतः धृष्यन्ति, धृष्यसि धृष्यथः धृष्यथ, धृष्यामि धृष्यावः धृष्यामः। लोटि ध्रुवतु ध्रुवतात् ध्रुवतां ध्रुवन्तु, ध्रुव ध्रुवतात् ध्रुवतं ध्रुवत, ध्रुवानि ध्रुवाव ध्रुवाम। लङि अध्रुवत् अध्रुवताम् अध्रुवन्, अध्रुवः अध्रुवतम् अध्रुवत, अध्रुवम् अध्रुवाव अध्रुवाम। विधिङि
ध्रुवे ध्रुवेतां ध्रुवेयुः ध्रुवेः ध्रुवेतं ध्रुवेत ध्रुवेयं ध्रुवेव ध्रुवेम आशीलिङ्गि ध्रुयाद् ध्रुयास्तां ध्रुयासुः ध्रुयाः ध्रुयास्तं ध्रुयास्ता ध्रुयासं ध्रुयास्व ध्रुयास्म लुङि अध्रुवीत् अध्रुविष्टाम् अध्रुविषुः अध्रुवीः अध्रुविष्टम् अध्रुविष्टा अध्रुविषम् अध्रुविष्व अध्रुविष्म लृङि अध्रुष्यत् अध्रुष्यताम् अध्रुष्यम् अध्रुष्यः अध्रुष्यतम् अध्रुष्यत अध्रुष्यम् अध्रुष्याव अध्रुष्याम सम्यक् ततः ध्रुव इत्येवमपि अयं धातुः पठ्यते इति खलु उक्तम् अतः ध्रुवति ध्रुवतः ध्रुवन्ति ध्रुवसि ध्रुवतः ध्रुवत ध्रुवामि ध्रुवावः ध्रुवामः ततः लिट् लकारे तु तत्र दुध्राव ध्रुव ध्रुवधातुः खलु कथं रूपं भवेत् ध्रुव अ दुध्रुव अ ततः उदावृद्धिः अपि स्यात् दुध्राव एवं दुध्राव दुध्रुव दुध्रुवतुः दुध्रुवुः दुध्रुविथ दुध्रुवतुः दुध्रुव दुध्राव दुध्रुव दुध्रुविव दुध्रुविम एवं खलु ध्रुविता ध्रुवितारो ध्रुवितारः ध्रुवितासि ध्रुवितास्थः ध्रुवितास्थ ध्रुवितास्मि ध्रुवितास्व ध्रुवितास्म इति लोटि लृटि ध्रुविष्यति ध्रुविष्यतः ध्रुविष्यन्ति ध्रुविष्यसि ध्रुविष्यथः ध्रुविष्यथः ध्रुविष्यामि ध्रुविष्यावः ध्रुविष्यामः लोटि लृटि जातानि लोटि ध्रुवत ध्रुवता ध्रुवतां ध्रुवन्तु ध्रुव ध्रुवता ध्रुवतं ध्रुवत ध्रुवाणि ध्रुवाव ध्रुवाम लङि अध्रुवत् अध्रुवताम् अध्रुवन् अध्रुवः अध्रुवतम् अध्रुवता अध्रुवम् अध्रुवाव ध्रुवाम विधिलिङि ध्रुवेत् ध्रुवेतां ध्रुवेयुः ध्रुवेः ध्रुवेतं ध्रुवेत ध्रुवेयं ध्रुवेव ध्रुवेम आशीलिङि ध्रुव्यात् ध्रुव्यास्तां ध्रुव्यासुः ध्रुव्याः ध्रुव्यास्तं ध्रुव्यास्त ध्रुव्यासं ध्रुव्यास्व ध्रुव्यास्म लुङि अध्रुवीत् अध्रुविष्टाम् अध्रुविषुः अध्रुवीः अध्रुविष्टम् अध्रुविष्टा अध्रुविषम् अध्रुविष्व अध्रुविष्म लृङि अध्रुविष्यत् अध्रुविष्यताम् अध्रुविष्यन् अध्रुविष्यः अध्रुविष्यतम् अध्रुविष्यत अध्रुविष्यम् अध्रुविष्याव अध्रुविष्याम सम्यक् इति इमानि रूपाणि भवन्ति अग्रे धातुः अस्ति कुङ् शब्दे इति दीर्घान्तः इति मूले उक्तं खलु दीर्घान्तः इति कैयटादयः एतं दीर्घान्तमपि मन्वते ततश्चायं सेटु अस्तु ह्रस्वान्तः इति न्यासकारः तत्र कुता अकुत इत्यादीनि रूपाणि भवन्ति दीर्घान्तपक्षे तु कुविता कुवितारो इत्यादीनि च रूपाणि भवन्ति आदौ दीर्घपक्षे रूपाणि वदामः नैव आदौ ह्रस्वपक्षे एव वदामः यतोहि ग्रन्थे आदौ ह्रस्वस्यैव नाम साक्षात् ह्रस्वस्यैव व्याख्यानम् उपस्थापनं कृतमस्ति खलु अतः कुवते कुवेते कुवन्ते कुवसे कुवेथे कुवध्वे कुवे कुवावहे कुवामहे लिटि चुकुवे चुकुवाते चुकुविरे चुकुविषे चुकुवाथे चुकुविड्वे चुकुवे चुकुविवहे चुकुविमहे लुटि कुता कुतारो कुतारः कुतासे कुतासाथे कुताध्वे कुताहे कुतास्वहे कुतास्महे लृटि कुष्यते कुष्येते कुष्यन्ते कुष्यसे कुष्येथे कुष्यध्वे कुष्ये कुष्यावहे कुष्यामहे लोटि कुवतां कुवेतां कुवन्तां कुवस्व कुवेथां कुवध्वं कुवै कुवावहै कुवामहै लङि अकुवत् अकुवतां नैव मया पूर्वं रूपाणि सम्यक् नोक्तानि वा इति सम्यगेव उक्तानि लुटि कथम् आत्मनेपदी खलु ङित्वात् आत्मनेपदत्वं भवति अतः कुता कुतारो कुतारः कुतासे कुतासाथे कुताध्वे कुताहे कुतास्वे कुतास्महे लृटि कुष्यते कुष्येते कुष्यन्ते कुष्यसे कुष्येथे कुष्यध्वे कुष्ये कुष्यावहे कुष्यामहे लोटि कुवतां कुवेतां कुवन्तां कुवस्व कुवेथां कुवध्वं कुवै कुवावहै कुवामहै लङि अकुवता अकुवेताम् अकुवन्ता अकुवथाः अकुवेथाम् अकुवध्वम् अकुवे अकुवावहि अकुवामहि विधिलिङि कुवेत कुवेयातां कुवेरन् कुवेथाः कुवेयाथां कुवेध्वं कुवेवहि कुवेमहि आशीर्लिङि कुविशीष्ट कुविशीयास्तां कुविशीरन् कुविशीष्ठाः कुविशीयास्थां कुविशीध्वं
नैव कुशीष्ठकुशीयास्तां कुशीरन् कुशीष्ठाः कुशीयास्तां कुशीष्ठं कुशीय कुशीवहि कुशीमहि लृङि अकुता एवं खलु अकुत अकुशाताम् अकुशत अकुधाः अकुशाथाम् अकुष्ठम् अकुशि अकुष्वहि अकुष्महि लृङि अकुष्यत अकुष्येताम् अकुष्यन्त अकुष्यथाः अकुष्येथाम् अकुष्यध्वम् अकुष्ये अकुष्यावहि अकुष्यामहि सम्यक् अयं दीर्घान्तोऽपि इति केचन वदन्ति खलु तर्हि कथं रूपाणि कुवते कुवेते कुवन्ते कुवसे कुवेते कुवद्भे कुवे कुवावहे कुवामहे लिटि चुकुवे चुकुवाते चुकुविरे चुकुविषे चुकुवाते चुकुविड्भे चुकुविरे चुकुविवहे चुकुविमहे लुटि कुविता कुवितारो कुवितारः कुवितासे कुवितासाथे कुविताद्धे कुविताहे कुवितास्वहे कुवितास्महे लिटि कुविष्यते कुविष्येते कुविष्यन्ते कुविष्यसे कुविष्येते कुविष्यद्भे कुविष्ये कुविष्यावहे कुविष्यामहे लोटि कुवत कुवे नैव कुवतां कुवेतां कुवन्तां कुवस्व कुवेतां कुवध्वं कुवै कुवावहि कुवामहि लङि अकुवता अकुवेताम् अकुवन्ता अकुवथाः अकुवेताम् अकुवध्वम् अकुवे अकुवावहि अकुवामहि विधिनिः कुवेता कुवेयातां कुवेरन् कुवेथाः कुवेयातां कुवेध्वम् कुवेय कुवेवहि कुवेमहि आशिलिङि कुविशीष्ट कुविशीयास्तां कुविशीरन् कुविशीष्ठाः कुविशीयास्तां कुविशीष्ठुं कुविशीय कुविशीवहि कुविशीमहि लङि अकुविष्टा अकुविशाताम् अकुविशत अकुविष्ठाः अकुविशाथाम् अकुविध्वम् अकुविशी अकुविष्वहि अकुविष्महि लृङि अकुविष्यत अकुविष्येताम् अकुविष्यन्त अकुविष्यथाः अकुविष्येथाम् अकुविष्यध्वम् अकुविष्ये अकुविष्यावहि अकुविष्यामहि सम्यक् इति कु इति दीर्घान्तपक्षे एतानि रूपाणि भवन्ति मूले उक्तं वृत् नाम कुटादयः वृत्ताः गताः इति नाम कुटादयः अपि गताः अपि च प्रकृते परस्मैपदिनः एते धातवः अपि सम्पन्नः अत्र तदेव मध्ये गुरी इति परस्मै आत्मनेपदी पठितः कुम् इति च आत्मनेपदी पठितः तावदेव अन्ये तु धातवः प्रायशः अत्र अस्माभिः नाम अस्मिन् गणे अस्मिन् समूहे परस्मैपदिनः एव पठिताः अस्तु अग्रे पश्यामः अधुना किं कथयति पृङ् व्यायाम इति मूले द्रष्टव्यं पृङ् व्यायामे इत्यस्ति प्रायेण व्याङ् पूर्वः वि अपि च आङ् इति उपसर्गद्वयपूर्वगत इव इदमुच्यते नाम ऐन् धातुः प्रयुज्यते इति ह्रस्वान्तो यमनिट् अयं ह्रस्वान्तः वर्तते अनिट् च वर्तते इति सम्यक् हृद्धनोः से इति इटं मत्वा आह व्यापारिष्यते आदौ किमुक्तं मूले रिङ् षयग्लिङ्षु इत्यनेन सूत्रं पठितमस्ति पूर्वं शप्रत्ययस्य प्रसङ्गः अस्ति अग्रे इयं केन अचिष्णुधातुः योर्यं व्याप्रियते इति नाम तत्र वि आ पृ रिङ् इयं व्याप्रियते अस्तु प्रियते इति परन्तु वि आङ् पूर्वकतया अयं प्रयुज्यते प्रायेण अतः एवमुच्यते एवं खलु अतः कथं रूपाणि व्याप्रियते व्याप्रियेते व्याप्रियन्ते ङित् अस्ति अतः अनुदात्तं ङितात्मनेपदमित्यनेन ङित्वं अत्र आत्मने पदप्रत्यये परत एव रूपाणि भवन्ति अथवा आत्मनेपदी एव अयं धातुः व्याप्रियते व्याप्रियेते व्याप्रियन्ते व्याप्रियसे व्याप्रियेते व्याप्रियद्भे
व्याप्रिये व्याप्रियावहे व्याप्रियामहे लिटि मूले तत्र व्यापप्रे व्याप्रपाते एवं रूपद्वयं दत्तमस्ति नाम वियाङ् इति उपसर्गद्वयं विहाय द्वित्व अभ्यासकार्यादिकं सर्वं विधाय इत्थं रूपाणि भवन्ति इति भावः। व्यापप्रे व्यापप्राते व्यापप्रिरे व्यापप्रिषे व्यापप्राथे व्यापप्रिढ्वे व्यापप्रिध्वे उत्तमपुरुषे व्यापप्रे व्यापप्रिवहे व्यापप्रिमहे लुटि व्यापृत्ता व्यापृत्तारो व्यापृत्तारः व्यापृत्तासे व्यापृत्तासाथे व्यापृत्ताध्वे व्यापृत्ताहे व्यापृत्तास्वहे व्यापृत्तास्महे लुटि व्यापरिष्यते व्यापरिष्यति इत्युक्तं खलु व्याख्यात्र उक्तं वृद्धनोः चेति इटं मत्वा व्यापरिष्यते व्यापारिष्यते इति न व्यापरिष्यते इति अस्तु व्यापरिष्यते व्यापरिष्येते व्यापरिष्यन्ते व्यापरिष्यसे व्यापरिष्येते व्यापरिष्यध्वे व्यापरिष्ये व्यापरिष्यावहे व्यापरिष्यामहे इति इमानि रूपाणि अत्र भवन्ति। ततः अग्रे लकारो भवति लोट् व्याप्रियतां व्याप्रियेतां व्याप्रियन्तां व्याप्रियस्व व्याप्रियेतां व्याप्रियध्वं व्याप्रियै व्याप्रियावहै व्याप्रियामहै लङ् व्याप्रियता यदि अडागमः तु अनन्तरमेव भवति उपसर्गानन्तरं धातोश्च पूर्वं व्याप्रियता व्याप्रियेतां व्याप्रियन्ता व्याप्रियथाः व्याप्रियेतां व्याप्रियध्वं व्याप्रिये व्याप्रियावहि व्याप्रियामहि विधिनि व्याप्रियेता व्याप्रियेयातां व्याप्रियेरन् व्याप्रियेथाः व्याप्रियेयाथां व्याप्रियेध्वं व्याप्रियेय व्याप्रियेवहि व्याप्रियेमहि आशीलिङ्गि व्यापृशिष्ट व्यापृशीयास्तां व्यापृशीरन् व्यापृशिष्ठाः व्यापृशीयास्थां व्यापृशीध्वं व्यापृशीय व्यापृशीवहि व्यापृशीमहि लुङि व्यापृता व्यापृषातां व्यापृषत व्यापृथाः व्यापृषातां व्यापृध्वं व्यापृषि व्यापृष्वहि व्यापृष्महि लृङि व्यापरिष्यत व्यापरिष्येतां व्यापरिष्यन्त व्यापरिष्यथाः व्यापरिष्येतां व्यापरिष्यध्वं व्यापरिष्ये व्यापरिष्यावहि व्यापरिष्यामहि इति इमानि रूपाणि भवन्ति। सम्यक् ततः अग्रे भवति मृङ् धातुरनिट् नाम मृङ् इति धातुः भवति अग्रिमः मृङ् प्राणत्यागे इत्यस्ति। तत्र कश्चन विशेषः उच्यमानः वर्तते सूत्रं पठित्वैव तं विशेषं वयं ज्ञास्यामः। व्याख्याता इङ्गितं करोति म्रियतेः तत्र मूले सूत्रं वर्तते म्रियतेर्लुङ्लिङोश्च प्राथमिकमिदं सूत्रं वर्तते नाम प्रथमाध्यायस्थं म्रियतेः इति पञ्चमी विभक्तेः एकवचनान्तं भवति लुङ्लिङोः इति षष्ठ्यन्तं षष्ठी बहुवचनान्तं द्विवचनान्तं लुङ् च लुङ्लिङो तयोः लुङ्लिङो च इति अव्ययपदम् आहत्य त्रीणि पदानि अस्मिन् सूत्रे भवन्ति म्रियतेः लुङ्लिङोः च एव तत्र किं किमत्र अनुवर्तते द्रष्टव्यं। व्याख्याता कथयति अनुदात्तङ्गितात्मनेपदमित्यतः आत्मनेपदमित्यनुवर्तते चकारेण शदेः शितः इत्यतः शित इति अनुगृह्यते प्रकृतिभूतादित्यध्याहार्यं तदाह लुङ्लिङोरिति मूलसूत्रार्थः द्रष्टव्यः। लुङ्लिङोः शितश्च प्रकृतिभूतात् मृङः तं स्यात् एवं खलु
नान्यत्र खलु तं स्यात् व्याख्याता कथयति आत्मनेपदं स्यात् इत्यर्थः। म्रियमाण इत्यत्र आनस्यापि इष्टत्वात् ननु ङित्वादेव सिद्धे किमर्थम् इदमित्याशङ्क्याः नियमार्थमिदम् इत्याह नान्यत्रेति खलु अन्यत्र तु न सूत्रार्थः भवतः खलु। मृङ् धातोः तत्र नाम क्व आत्मनेपदं भविष्यति इति एतेन उच्यमानं वर्तते। लुङ्लिङोः शितश्च प्रकृतिभूतान् मृङः तं स्यात् नान्यत्र अन्यत्र तु न एवं खलु व्याख्याता कथयति। तर्हि ङित्वं व्यर्थम् इत्यतः ङित्वं स्वरार्थम् इति मूले उक्तं खलु। ङित्वं स्वरार्थं कथयति तास्यनुदात्तिं इदुपदेशाल्लसार्वधातुमनुदात्तुम् इत्येतदर्थम् एतदर्थम् अत्र ङित्वं विहितं वर्तते इति भावः खलु। अस्तु तर्हि पश्यन्तु अवधानं कुर्वन्तु। नाम लुङ्लिङोः शितश्च प्रकृतिभूतान् मृङः तं स्यात् वा न वा तत्रैव तं भविष्यति अपि च शितश्च यत्र श इति शित् आगमिष्यति तत्र च प्रकृतिभूतात् तं भविष्यति अन्यत्र न भविष्यति। सम्यक्। तर्हि लट्लकारे शित् भवति वा भवति खलु कः अयं श अतः प्रकृते तं भविष्यति। अतः म्रियते म्रियेते म्रियन्ते म्रियसे म्रियेथे म्रियध्वे इति लटिरूपाणि भवन्ति। लिटि तु लुङ् नास्ति लिङ् नास्ति अपि च शिदपि नास्ति। सम्यक्। अतः अत्र तं न भविष्यति। अत्र परस्मैपदत्वं भविष्यति। ममार मम्रतुः मम्रुः ममरिथ मम्रथुः मम्र ममार ममर मम्रिव मम्रिव लुटि अपि मृतेर्लुङ्लिङोश्च इत्यत्र उक्तानि निमित्तानि न सन्ति कृत्वा परस्मैपदमेव भविष्यति। मर्ता मर्तारो मर्तारः मर्तासि मर्तास्थः मर्तास्थ मर्तास्मि मर्तास्वः मर्तास्मः। लुटि लृटि तत्र अपि निमित्तानि न सन्ति। आत्मनेपदनिमित्तानि नाम एतेन सूत्रेण निबद्धानि यानि निमित्तानि तानि न सन्ति इति कृत्वा परस्मैपदत्वमेव। मरिष्यति मरिष्यतः मरिष्यन्ति मरिष्यसि मरिष्यथः मरिष्यथः मरिष्यामि मरिष्यावः मरिष्यामः लोटि तु श इति भवत्येव। अतः अत्र आत्मनेपदत्वमेव। म्रियतां म्रियेतां म्रियन्तां म्रियस्व म्रियेथां म्रियध्वं म्रियै म्रियावहै म्रियामहै लङि तत्र आत्मनेपदत्वमेव पुनः। यतोहि श अस्ति अत्र अम्रियत अम्रियेताम् अम्रियन्त अम्रियथाः अम्रियेथाम् अम्रियध्वम् अम्रिये अम्रियावहि अम्रियामहि। विधिलिङि अपि आत्मनेपदत्वमेव। म्रियेत म्रियेयातां म्रियेरन् म्रियेथाः म्रियेयाथां म्रियेध्वं म्रियेध्व म्रियेय म्रियेवहि म्रियेमहि। आशीर्लिङि तु परिगणनं कृतमस्ति सूत्रे। अतः अत्र अपि आत्मनेपदमेव। नाम लिङा तत्र आशीर्लिङो वा विधिलिङो वा इति न उक्तं। यः कोऽपि लिङो वा भवतु आत्मनेपदत्वमेव। अतः मृषीष्ट मृषीयास्तां मृषीरन् मृषीष्ठाः मृषीयास्थां मृषीध्वं मृषीय मृषीवहि मृषीमहि। लुङि अत्र तद् लुङः ग्रहणसामर्थ्यादेव सूत्रे प्रकृते आत्मनेपदत्वमेव। अमृत अमृष अमृषाताम् अमृषत अमृथाः अमृषाथाम् अमृढ्वम् अमृषि अमृष्वहि अमृष्महि। लृङि अमरिष्यत् अमरिष्यताम् अमरिष्यन् अमरिष्यः अमरिष्यतम् अमरिष्यत अमरिष्यम् अमरिष्याव अमरिष्याम इति इमानि रूपाणि भवन्ति। व्याख्याता किं कथयति म्रियते इति शे कृते रिङ् ञौ इति भावः ऋदन्तत्वात् इति भारद्वाजमतेऽपि नेट् इति इत्यतः ममर्थ मूले अस्ति खलु ममर्थ। अग्रे कथयति मम्रिव इति कथयति क्रादिनियमात् इट् मर्ता ऋद्धनोः सेति मत्वाः मरिष्यति मूले उक्तं खलु मरिष्यति।
विशिष्टम् अमृत इति अन्यानि रूपाणि तु अस्माभिः उक्तान्येव इति व्याख्यागताः च भवन्ति तत्र विशेषाः। अग्रे इदानीं कथयति, मूले कथयति, अथ परस्मैपदिनः सप्तधातवः इदानीं परस्मैपदिनः उच्यन्ते इति भावः। कथयति रिपिगतौ इति मूले नाम पृथक् धातुद्वयमस्ति। रिपिगतौ व्याख्याता कथयति द्वाविमौ अनिटौ एवं खलु। व्याख्याता कथयति ननु शे कृते तिपमाश्रित्य इकारस्य परत्वात् लघुपदगुणः स्यादित्यत आह। अन्तरङ्गत्वाद् इति लघुपदगुणात् अन्तरङ्गत्वाद् इयङ्, अतः रियति पियति रेता पेता इति इमानि रूपाणि दत्तानि सन्ति। वयम् आदौ तावत् रि धातोः रूपाणि वदामः। सम्यक्। तत्र रियति रियतः रियन्ति, रियसि रियथः रियथः रियामि रियावः रियामः। लिटि रिराय रिर्यतुः रिर्युः एवं खलु। अभ्यासद्वित्वादिकं सर्वं कृत्वा रिरयिथ रिरेथ रिर्यथुः रिराय रिरय रिरीव रिरीम इति इमानि रूपाणि भवन्ति। लुटि रेता रेतारौ रेतारः रेतासि रेतास्थः रेतास्थ रेतास्मि रेतास्वः रेतास्मः। लृटि रेष्यति रेष्यतः रेष्यन्ति रेष्यसि रेष्यथः रेष्यथः रेष्यामि रेष्यावः रेष्यामः। लोटि रियतु रियतात् रियतां रियन्तु, रिय रियतात् रियतं रियतरियाणि रियाव रियाम। लङि अरियत् अरियताम् अरियन् अरियः अरियतम् अरियता अरियम् अरियाव अरियाम। विधिलिङि रियेत् रियेतां रियेयुः रियेः रियेतं रियेत रियेयं रियेव रियेम। आशिलिङि रियात् रियास्तां रियासुः रियाः रियास्तं रियास्त रियासं रियास्व रियास्म। लुङि अरैषीत् अरैष्टाम् अरैषुः अरैषीः अरैष्टम् अरैष्ट अरैषम् अरैष्व अरैष्म। लृङि अरेष्यत अरेष्यताम् अरेष्यन् अरेष्यः अरेष्यतम् अरेष्यत अरेष्यम् अरेष्याव अरेष्याम इति इमानि भवन्ति तत्र रूपाणि। सम्यक्। अग्रे पि इति अस्ति खलु, तस्यापि रूपाणि वदामः धातोः। पियति पियतः पियन्ति पियसि पियथः पियथ पियामि पियावः पियामः। लिटि पियाय पिप्यतुः पिप्युः पिपयिथ पिपेथ पिप्यथुः पिप्य। पियाय नैव, पुनः वदामि, पिपाय पिप्यतुः पिप्युः एवं खलु। पिपयिथ पिपेथ अत्र विकल्पेनेट्, पिप्यथुः पिप्य, पिपाय पिपय पिप्पिव पिप्पिम। लुटि पेता पेतारौ पेतारः पेतासि पेतास्थः पेतास्थ पेतास्मि पेतास्वः पेतास्मः। लृटि पेष्यति पेष्यतः पेष्यन्ति पेष्यसि पेष्यथः पेष्यथः पेष्यामि पेष्यावः पेष्यामः। लोटि पियतु पियतात् पियतां पियन्तु पिय पियतात् पियतं पियत पियानि पियाव पियाम। लङि अपियत् अपियताम् अपियन् अपियः अपियतम् अपियत अपियम् अपियाव अपियाम। विधिलिङि पियेत् पियेतां पियेयुः पियेः पियेतं पियेत पियेयं पियेव पियेम। आशिलिङि पियात् पियास्तां पियासुः पियाः पियास्तं पियास्त पियासं पियास्व पियास्म। लुटि अपैषीत् अपैष्टाम् अपैषुः अपैषीः अपैष्टम् अपैष्ट अपैषम् अपैष्व अपैष्म। लृङि अपेष्यत् अपेष्यताम् अपेष्यन् अपेष्यः अपेष्यतम् अपेष्यत अपेष्यम् अपेष्याव अपेष्याम। लटि नैव, लृङ्लकारस्य सम्पन्नानि खलु रूपाणि। अग्रे धातुः वर्तते धिधारणे, अस्यापि रूपाणि वदामः। सम्यक्। अस्तु, अस्य धातोः रूपाणि अग्रिमे पाठे, इतः अग्रिमे पाठे पठिष्यामः।
अद्यतनपाठः तावत् अस्माभिः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुणैर्महर्षिभिर्हृदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तुदादिप्रकरणस्यास्य अस्माकं क्रमे एषः तत्र सप्तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।